गणेशपुराणं क्रीडाखण्ड अष्टाविंशोऽध्यायः। भीमस्य पूर्ववृत्तान्तः। कवच स राजकार्यं कुरुते स्वयं भुङ्क्ते वरस्त्रियः राष्ट्रे शृणोति रामांसो पतिवा सपतिं तत् बलादानयते भोक्तुं क्रन्दतां रुदनमपि न वा गणयते ज्ञाते भेदं विषयलम्पटः या चोन्नतकुचा नारी तस्य दृष्टे पथं गता तामालिङ्ग्यत्य सौकामे चुम्बते मां यमत्यपि परद्रव्याणि गृह्णाति स्त्रियोऽपि स बलात् पुनः सोऽपि तादृग्गुणो मन्त्री दुष्टबुद्धिपथे रतः एवं दुराचाररतो न कन्यां न च मातरं न वर्जयन्त सम्भोगे भगिनीमपि निर्घृणा न ब्रह्महत्यामनुत न स्त्रीबालवधं तथा एवं पापसमाचारो पामस्य पर्वताविव आस्तामुभो दुष्टबुद्धिराजामात्यो सुदुस्सह न ब्राह्मणो यतिर्वापि तद्गृहे याति भिक्षितुम् न राष्ट्रे नाम तस्यापि गृह्णाति प्रकृतिरपि एकदा मृगयार्थं तौ यात स्म गहनं वनं घ्नतस्म मृगयूथानि पक्षियूथान्यनेकशः तानि प्रापय्य नगरम् अश्वारूढो स्वयं पुनः वैनायकं महास्थानं पथितो पश्यत स्मः यस्मिन् विराजिते मूर्तेर्जीर्णा वैनायकी शुभा स्थापिता रामपित्रा सा पुत्रार्थं कुर्वता तपः भक्त्या साक्षात्करो यत्र देवदेवो विनायकः दशाक्षरेण मन्त्रेण ध्यायत बहुवासरम् दत्त्वा तस्मै वरान् देवो विधत्ते वाञ्छितानपि ततो वसिष्ठहस्तेन तेनेयं स्थापिता दृढा वरदेति च नामास्य वसिष्ठेन कृतं ततः अस्य दर्शनतो नॄणां पुरुषार्थश्चतुर्विधः स्मरणात् पूजनाद्वापि सित्स्यते नात्र संशयः एवं वसिष्ठवाक्येन स्थानं तद्भुवि पप्रथे गणेशभजनेनास्य स्मरणेनार्चनेन च रामलक्ष्मणभरतः शत्रुघ्नसहितसुताः जाता लोकेषु विख्याताः सर्वज्ञाशूरसम्मतः एवं दृष्ट्वा महारम्यं प्रासादं राजनिर्मितम् उत्तरे तुरश्वपृष्ठात् राजामात्योपपूजतुः पत्रैः पुष्पैर्नेमतुस्तं सर्वपापाहरं विभुं प्रदक्षिणीकृत्य विभूम्
ईयथो क्षणमात्रतः एतदेव परं पुण्यं दैवाज्जातं तयोस्तदा एवं पापसमाचारो राज्यं कृत्वात्तममृतुः बद्ध्वा पाशैर्याम्यदूतैर्नीतौ तौ शमनान्तिकम् चित्रगुप्तं समाऊय पप्रच्छ स शुभाशुभम् तेनोक्तं न तयोरस्ति पुण्यलेशो रवे सुत पापानां गणनां नास्ति दूतांश्चैवेदमब्रवीत् बध्यतामेतौ लोहदण्डेन पात्यताम् कुण्डे वीचिमये पङ्क्ति सहस्रपरिवत्सरान् एकं कस्मिन् क्रमेणैतौ कुण्डे भुक्त्वा घसञ्चयान् क्षिप्यतां मृत्युलोके च नीचयोनि गतावुभो अनयो पुण्यलेशोऽस्ति दूता शृणुत तत्कृतिम् प्रसङ्गादर्चितो दृष्टो देव आभ्यां गजाननः तेन पुण्येन सोऽप्येत बुद्धिरिष्यति तत्र वै एवमाकर्ण्य तद्वाक्यं दूतैर्बद्धौ हतौ दृढम् कुम्भीपाक्ये शोणितोदे निरयेरौरवेपिता निक्षिप्तौ कालकोटे च क्रमशः शतवत्सरान् तामिस्रे पूयशोणितकर्दमे कण्टकेतो क्षताङ्गौ तौ सन्तप्ततप्तबालुके विक्षतौ कृमिभिस्तत्र भृशं शोचे मुखैरुभो असि पत्र वने घोरे ततो नीतावो भावपि यत्र शस्त्राभिघातेन वर्ष्मभिद्यति तापिनां ततस्तप्तशिलायां तौ निष्पेष्टौ घनघाततः भुञ्जन्तो नरकाणेकविंशतिं बहुवासरम् न दुःखं शक्यते वक्तुं शेषतस्तयोः एवं कृते सहस्राणि भुक्त्वा भोगान् अनेकशः निस्तीर्णभोगौ तौ पाप शेषेण भुवमागत एको जातः काकयोनौ कौशिको भूत् परोऽपि च तत एको दर्दुरो भूत् अपरसरटो भवत् तत एको विषधरो परो भूत् वृश्चिकोऽपि च तत्रापि कुर्वत पापं नानालोकान् वेधंशतः श्वमार्जारयोर्योणौ जातौ नकुलसुकरो वृक्कजम्बूकयोर्योणौ जातौ घोटकगर्दभो तत उष्ट्रगजौ जातौ ततो नक्रमहझषो ततो व्याघ्र मृगौ जातौ ततो वृषभमाहिषो एवं नानायोनिगतौ जातौ चाण्डालकीटका राक्षसी बिल्लयोर्योणौ ततश्चान्ते समीयतुः पिङ्गाक्षो दुर्भुतिरिति नाम्नाख्यातो च भूतले आजन्मकृतपापस्य कथ्यते बहुदोषता
यदा तौ राजप्रकृति आस्तां पापरतो पुरा एकं पुण्यं तयोरासीन् मृगयायां प्रसर्पतोः विनायकस्य नमनं दर्शनं च प्रदक्षिणा अर्चनं फलपुष्पाद्यैस्तुष्ट आसीद् गजाननः अगाधं तत्तयो पुण्यम् आसीत् तज्जन्म सञ्चितम् यदा पुरा राक्षसोऽसौ भीमं भक्षितुमागतः स आरूढ शमीवृक्षं तत्पत्राणि च मस्तके पतितानि गणेशस्य तुष्टभूत् स द्वयोरपि दिव्यदेहं तयोर्दत्त्वा स्वर्लोकं प्रापयद्विभुः एतत्ते कथितं पूर्वजन्म कर्म मया तयोः शमीपत्रार्चनादेव तुष्टोऽभूत् स गजाननः यथायं स्थापितस्तेन वामनेन तदप्यहम् कथयामि मुने सर्वं तदनुष्ठानमेव च यथा च गणनाथोऽस्य प्रसन्नो वरदोऽभवत् यथा च गणनाथोऽस्य प्रसन्नो वरदोऽभवत् इति श्रीगणेशपुराणे क्रीडाखण्डे बालचरिते भीमराक्षसयोर्जन्मवर्णनं नामाष्टाविंशतितमोऽध्यायः।